वास्तविकता स्वप्नयोः भेदः। श्यामः कृष्णः भीमः च एकस्यैव ग्रामस्य वासिनः युवकः। तेषां त्रयाणां समस्या अपि समाना। श्यामः गौरीनामिकां तरुणीं परिणेतुम् इच्छति, किन्तु निर्धनकुले जाताय तस्मै स्वपुत्रीं दातुं न इच्छतः स्म गौर्याः मातापितरौ। कृष्णः बुद्धिमान् सुन्दरश्च। सः धनिकस्य गणपतेः पुत्रीं स्वातिं परिणेतुम् इच्छति स्म। स्वातिः अपि कृष्णे अनुरागवती आसीत् एव। किन्तु गजपतिः दृढस्वरेण उक्तवान् आसीत्, यः प्रतिदिनं 100 रजतनाणकानि वा सम्पादयेत् तस्मै एव मम पुत्री दीयते, न अन्यस्मै इति। भीमः कमलायाम् अनुरक्तः आसीत्। कमला अपि भीमम् इच्छति स्म। किन्तु कमलायाः मातापितरौ इच्छतः स्म यत् विवाहानन्तरं वरः स्वगृहं परित्यज्य अस्मद्गृहे एव निवसेत् इति। भीमस्य मातापितरौ वृद्धौ। भीमात् ऋते अन्यः आश्रयः न आसीत् तयोः। अतः मातापितरौ परित्यक्तुं न इच्छति स्म भीमः। एकदा ते त्रयः अपि एकत्र मिलितवन्तः। त्रयः अपि स्वकथाम् अन्यौ उक्तवन्तः। ततः परिस्थितिविषये तेषां मध्ये चर्चा प्रवृत्ता। अन्ते ते निर्णीतवन्तः, धनाभावः एव अस्माकं त्रयाणाम् अपि समस्यायाः मूलकारणम्। अस्मत्समस्या परिहारार्थं प्रभूतं धनम् आवश्यकम् एव। तावत् धनं सम्पादयितुम् अस्माकं सामर्थ्यं कस्यापि नास्ति। अतः इदानीम् आत्महत्या एव शरणम् अस्माकम् इति। तदनुगुणं ते एकस्यां रात्रौ ग्रामसीमायां स्थितस्य पर्वतस्य शिखरस्य अग्रभागे स्थित्वा पतनार्थं सिद्धाः सन्तः नेत्रे निमील्य भगवन्तं प्रार्थितवन्तः। भगवन्, अग्रिमजन्मनि वा अस्मान् त्रीन् अपि महाधनिकान् करोतु इति। प्रार्थनां समाप्य यावत् ते पतनार्थम् उद्युक्ताः, तावता पृष्ठभागतः कश्चन गम्भीरः कण्ठध्वनिः श्रुतः। अलम् अविवेकेन निवार्यतां पतनप्रयत्नः, अन्यथा घोरः परिणामः प्राप्येत इति। ते मुखं परिवृत्य पृष्ठतः दृष्टवन्तः। तत्र कश्चन महात्मा स्थितः आसीत्। सः तान् अवदत्, भगवता दत्तम् अमूल्यं वरम् एव जीवनं नाम। आत्महत्यया तस्य समापनं पापाय। समस्यातः भीतिं प्राप्य आत्महत्यार्थं प्रयत्नः क्रियते चेत् समस्यायाः परिहारः तु न भवति, प्रत्युत समस्यायाः जटिलता वर्धिष्यते। आत्महत्यया मरणं प्राप्तं चेत् नरकं प्राप्यते। नरकवासः कष्टाय, ततः नीचगतिः प्राप्यते। जीवनस्य समस्यायाः परिहारः जीवने एव प्राप्तव्यः, न तु मरणतः इति। महात्मनः वचनं श्रुत्वा ते आदौ क्षणकालं दिग्भ्रान्ताः। अनन्तरं विवेकं प्राप्य ते चिन्तितवन्तः, महतः पापात् एषः महात्मा अस्मान् रक्षितवान् इति। अतः ते आत्महत्याविचारं परित्यक्तवन्तः। किन्तु जीवने अपि विशेषेच्छा तेषां न आसीत्। अतः ते विनयेन नमस्कृत्य महात्मानम् उक्तवन्तः, महात्मन्, अस्मान् भवान् मरणात् निवारितवान्, किन्तु जीवने आसक्तिः नास्ति अस्माकम्। अतः अग्रे किं करणीयम् इति भवता एव निर्देष्टव्याः वयम् इति। एकया दृष्ट्या भवतां जीवनं समाप्तम् अस्ति। अतः
अवशिष्टस्य जीवनस्य विषये भवतां नास्ति अधिकारः। भगवता एव भवन्तः रक्षिताः। अतः शेषजीवनं भगवत्कार्यार्थं समर्पयन्तु भवतः। स्वसमस्यां भगवते समर्प्य गृहं प्रति गच्छन्तु भवन्तः। तेन सर्वं मङ्गलमयं भविष्यति। इति उक्त्वा सः महात्मा क्षणाभ्यन्तरे ततः अदृश्यः अभवत्। ते त्रयः ततः निर्गत्य कश्चित् मार्गम् अनुसृतवन्तः। मध्ये मार्गं कश्चन दृढकायः श्मश्रुलः दृष्टः। सः एतेषां कथां श्रुत्वा अट्टहासं प्रदर्श्य, आगच्छन्तु मया सह। जीवनस्य नूतनं मार्गम् अहं दर्शयिष्यामि। ततः धनं, प्रसिद्धिः, कीर्तिः इत्यादिषु भवन्तः यद्यत् इच्छन्ति तत्सर्वं प्राप्तुम् अर्हन्ति इति अवदत्। त्रयः तम् अनुसृतवन्तः। तान् स्वगृहं नीत्वा सः पातुं किमपि पेयं दत्तवान्। तस्य पातनात् ते त्रयः अपि अचेतनतां प्राप्य निद्रावशं गताः। अचेतनावस्थायां श्यामः एकं स्वप्नं दृष्टवान्। स्वप्ने सः राजकुमारत्वं प्राप्य गौरीं परिणीतवान् आसीत्। सुखमयं जीवनं तेन प्राप्तम् आसीत्। कृष्णेन अपि स्वप्नः दृष्टः। तत्र सः गणपतेः पुत्रीं परिणीय श्वशुरगृहे एव वासम् आरब्धवान्। श्वशुरगृहस्य स्वामी एव जातः सः। भीमेनापि स्वप्नः दृष्टः। तत्र कमला मातापित्रोः विरोधम् अपि अपरिगणय्य तं परिणीतवती। पुत्री इव श्वश्रूश्वशुरयोः सेवाम् आरब्धवती च। सचेतनताप्राप्तेः अनन्तरं त्रयाणाम् अपि मुखे प्रसन्नता दृश्यते स्म। स्वप्ने यद्दृष्टं तत् वास्तविकजीवने एव प्रवृत्तम् इति भावितवन्तः ते। स्वप्नवृत्तान्तं परस्परम् उक्तवन्तः ते। श्मश्रुलः तान् उक्तवान्, अहं भवद्भ्यः मादकम् औषधं मेलयित्वा जलं दत्तवान् आसम्। तस्य प्रभावतः भवन्तः स्वप्नं दृष्टवन्तः। तत् मादकौषधं पुष्पेभ्यः निर्मीयते। एतानि पुष्पाणि मम वाटिकायां वर्धन्ते। वाटिकायां कार्यं कर्तुं समर्थाः जनाः अपेक्ष्यन्ते। अहं भवद्भ्यः प्रतिमासम् उत्तमं वेतनं दास्यामि। प्रतिदिनम् एतादृशम् औषधम् अपि पातुं दास्यामि। भवन्तः अत्रैव वसन्तः वाटिकायां कार्यं कुर्वन्तु इति। एषः प्रस्तावः तेभ्यः अरोचत। अतः ते वाटिकायां कार्यम् अङ्गीकृतवन्तः। श्मश्रुलः तान् वाटिकां नीतवान्। वाटिकां प्रति गमनसमये कश्चन सर्पः कृष्णम् अदशत्। एतत् दृष्ट्वा सः श्मशुलः अवदत्, अनतिदूरे कश्चन महात्मा निवसति। तत्समीपम् एषः नेतव्यः। सः एकः एव एतस्य चिकित्सां कर्तुं समर्थः इति। श्यामः भीमः च कृष्णं महात्मनः आश्रमं प्रति नेतुम् उद्युक्तौ जातौ। एवं नयनसमये एव कृष्णः मध्ये मार्गं मूर्छां गतः। ततः नितरां भीतौ तौ वेगेन पदं स्थापयन्तौ आश्रमं प्राप्तवन्तौ। आश्रमे सः एव महात्मा आसीत् यश्च तान् आत्महत्यातः निवारितवान् आसीत्। तं दृष्ट्वा श्यामः भीमः च आश्चर्यचकितौ। सः महात्मा मन्त्रप्रयोगेण सर्पविषं निवार्य कृष्णम् उज्जीवितवान्। अनन्तरं सः तान् पृष्टवान्, बालाः स्वगृहं गच्छन्तु इति मया सूचितम् आसीत् खलु? किन्तु भवन्तः किमर्थम् अत्र आगताः? किं भवन्तः पुनरपि मार्गभ्रष्टाः? इति। ते प्रवृत्तं सर्वं निवेदितवन्तः विस्तरेण। सर्वं श्रुत्वा महात्मा पृष्टवान्, भवन्तः इदानीं नितरां बुभुक्षिताः स्युः खलु? किं खादितुम् इच्छन्ति भवन्तः? तद्नितरां दुर्लभं चेदपि अलं चिन्तया तस्य नाम कथयन्तु इति। ते स्वस्य इष्टतमानि खाद्यानि उक्तवन्तः।
ततः महात्मा अङ्गुल्या एकैकशः तेषां शिरः स्पृष्टवान्। अङ्गुलीस्पर्शतः ते स्वप्नावस्थां प्राप्तवन्तः। स्वप्ने ते अपेक्षितानि विविधखाद्यानि बहुधा खादितवन्तः। स्वप्नखादनानन्तरं तेषां जागरणं जातम्। जागरितेभ्यः तेभ्यः एकं कदलीफलम् एकं बीजपूरफलं च दत्त्वा सन्न्यासी उक्तवान्, एतानि खादित्वा बुभुक्षां निवारयन्तु भवन्तः। एतदतिरिच्य इदानीं दातुं किमपि नास्ति मत्समीपे इति। ते फलानि खादितवन्तः। अनन्तरं महात्मा पृष्टवान्, वास्तविकी तृप्तिः वास्तविकतया यत् लब्धं तस्य खादनतः प्राप्ता उत स्वप्ने अभीष्टानां खाद्यानां खादनतः लब्धा इति। वास्तविकखादनतः बुभुक्षा शान्ता जाता आसीत्। स्वप्नखादनतः च तृष्णा उद्बुद्धा आसीत्। एतत् अवगच्छन् श्यामः उक्तवान्, महात्मन्, सामान्यफलानां खादनतः एव बुभुक्षा शान्ता तृप्तिश्च लब्धा। स्वप्ने अभीष्टानि फलानि दृष्टानि, किन्तु ततः बुभुक्षा नाशान्ता तृप्तिः अपि न प्राप्ता इति। आवयोः अपि अयम् एव अनुभवः महात्मन् इति विनयेन उक्तवन्तौ कृष्णः भीमः च। मित्राणि, जीवनम् अपि एतादृशम् एव। सरलं जीवनं यद्यपि अनाकर्षकं स्यात् तथापि तदेव तृप्तिं जनयति, सार्थक्यं कल्पयति च। विविधानि अभीष्टानि यद्यपि रमणीयानि भवन्ति, किन्तु तानि प्रायः अलभ्यानि, स्वप्नलब्धफलानि इव वा। मृगमरीचिकायमाणानि तानि अस्मान् भ्रमगर्ते पातयन्ति। मृगतृष्णा यथा कस्यापि पिपासां शमयितुं सर्वथा न शक्नोति, तद्वत् एव तानि अभीष्टानि अपि तृप्तिं जनयितुं न शक्नुवन्ति। जीवने निराशां प्राप्य आत्महत्यार्थं प्रयत्नः, अवास्तविकस्य मिथ्यानन्दस्य अनुसरणं च मार्गभ्रष्टतायाः एव अन्यमुखायते। सः मादकपदार्थवणिक् भवतः सर्वान् भ्रमालोके पातयितुम् इच्छति स्म। भवन्तः नरकप्राप्तिभीत्या आत्महत्यातः निवृत्ताः, किन्तु अग्रे किं वा कृतम्? भ्रमालोके पतितुम् उद्युक्तम्। सामान्यनरकात् दूरे गत्वा रौरवनरके पतितं भवद्भिः किम् एतत् विवेकिनां लक्षणम् इति बोधितवान् सः महात्मा। इदानीं तेषु विवेकः उदितः। ते उक्तवन्तः, महात्मन्, द्वितीयवारम् अपि भवान् अस्मान् मरणात् रक्षितवान्। वस्तुतः वयं मार्गभ्रष्टाः आस्म। सर्पात् आत्मानं संरक्ष्य व्याघ्रमुखं प्रवेष्टुम् उद्युक्ताः आस्म वयम्। भवान् इदानीम् अस्मासु विवेकं जागरितवान्। भगवान् यावत् ददाति तावता एव सन्तोष्टव्यम्। वास्तविकजीवने प्राप्यमाणः आनन्दः काल्पनिकजीवने दृष्टात् स्वर्गसुखात् अपि श्रेष्ठतरः। भगवतः अनुग्रहेण प्राप्तम् एतत् जीवनं भगवत्सेवायै विनियुज्यते अस्माभिः इति। विवेकिनः एव एतादृशं निर्णयं कर्तुम् अर्हन्ति। भोः बालाः, चिरञ्जीवन्तु भवन्तः। उत्तमजीवनयापने भगवान् निश्चयेन भवतां साहाय्यं करिष्यति इति उक्त्वा तान् आशिषा अनुगृहीतवान् महात्मा। ते त्रयः अपि महात्मनः अनुज्ञां प्राप्य स्वग्रामं प्रति प्रस्थितवन्तः। तेषां जीवने अन्धकारः अपगतः आसीत्। उषःकाले च उपस्थितः आसीत्। कथा समाप्ता।